श्री स्वामी समर्थ तर मंडळी स्वामी हे ब्रह्मांडाचे नायक आहेत त्यांना पूर्ण ब्रह्मंडाचे ज्ञान असते आणि आपल्या भक्ताला झालेले कष्ट आणि त्यांचे दुःख स्वामी कसे बघू शकतील तुम्हाला जर पैशाची खूपच अडचण असेल खूप आर्थिक तंगी आले असेल तुम्हाला कोणीही साथ देत नसतील तुम्हाला कोणीही मदत करत नसतील तर स्वामींचा हा मंत्र बोलून स्वामींना हाक मारा मग बघा स्वामी तुमच्या मदतीला लगेच धावून येतील कारण या जगामध्ये जेव्हा मनुष्य मनुष्याची साथ देत नाही तेव्हा परमेश्वर आपल्या मदतीला येत असतो आपल्या मदतीसाठी हजार माणसांच्या पाया पडण्यापेक्षा एकांतात बसून स्वामींचा धावा करा स्वामींवर विश्वास ठेवल्यावर स्वामी तुम्हाला कधीच निराश करणार नाहीत तुमच्या सर्व समस्या दूर करण्यासाठी स्वामी लगेच धावून येतील कारण स्वामींचा हा मंत्र इतका प्रभावशाली आहे की तुमच्या सर्व आर्थिक अडचणी क्षणात दूर होतील विश्वास नसेल तर एकदा लावून बघा आणि बघा चमत्कार स्वामी तुम्हाला साक्षात दर्शन सुद्धा देतील फक्त त्यांना ओळखण्याचे सामर्थ्य आपल्याजवळ पाहिजे हा मंत्र तुम्ही पूर्ण ऐकला तरच त्याचे फळ मिळते मंत्र काहीसा असा आहे ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सोमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय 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 सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी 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 समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सोमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सोमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सोमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सोमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय सोमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय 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 सौमी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय स्वामी समर्थाय नमो नमः ॐ द्रां दत्तात्रयाय समी समर्थाय नमो नमः ॐ द्रां दत्तात्रियाय समी समर्थाय नमो नमः ओम द्राम दत्तात्रयाय स्वामि समर्थाय नमो नमः